ओम श्री परमात्मने नमः। तत्सदाय भक्तियोग अर्जुन उवाच एवं सतत जिक्ताजे भक्तस्थं पर्जिपासते जे चापक्षरमव्यक्तं तेषां के योगवित्तमः। श्री भगवान् उवाच मया वेश्य मनोजे नित्ययुक्त उपासते सदया परयोपेतस्ते मे युक्ततममतः जेतोऽक्षरमनिर्देश्य मव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थं चलन्द्रपं सनियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्रथमविमावेव सर्वभूतहिते रतः क्लेशाधिकारतरतेस्यामव्यक्तं सक्तचेतसम् अव्यक्ता हि गतिदुःखं देहवद्भिर्व्याप्यते जेतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मन्दायन्तः उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरापार्थ मया वेशितचेतसं मयैव मनादस्व मयि बुद्धिं निवेशय निवसिष्यसि मर्त्येव अर्थ उदनसंशयः अर्थजितं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिजस्तुं धनञ्जय अभ्यासाभ्यासमर्थोऽसि मत्परः परमभव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु तद्भवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानं विशिष्यते ध्यानं कर्मफलत्यागं सागच्छन्ति निरन्तरम् अद्वेष्टा सर्वभूतानां मौत्रे करुणेव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः येन केनचित् सततं योगी जतत्मधुरनिश्चयः मज्जर्पितो मनोबुद्धिजो मद्भक्तः स मे प्रियः यस्मान् द्विजते लोकलोकना द्विजते च हर्षमर्षभयोर्दे गैर्मुक्तो यशो च मे प्रियः अनपेक्ष्य शुचिर्दक्ष उदासीनो गतव्यत सर्वारम्भ परित्यागी जो मद्भक्तः स मे प्रियः जो न हृष्यति न तुष्टिं न शोचति न काङ्क्षति शुभपरित्यागी भक्तिमान् जः स मे प्रियः समः शत्रु च मित्रे च यथामानापमानयोः स्थितिर्मनि सन्तुष्टः येन केनचित् अनिकेतः स्थिरमति भक्तिमान् मे प्रियो नरः जे धर्ममृतमिदं यथोक्तं पर्युपासते श्रद्धे